ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वाविंशतितमश्लोकतः एकवारम् उच्चारणं कृत्वा स्मरामः। उपेक्ष्य नामरूपे द्वे उपेक्ष्य नामरूपे सच्चिदानन्दतत्परः सच्चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् समाधिं सर्वदा कुर्यात् हृदये वाथवा बहिः हृदये वाथवा बहिः सविकल्पो निर्विकल्पः सविकल्पो विकल्पो निर्विकल्पः समाधिर्द्विविधो हृदि समाधिर्विविधो हृदि दृश्यशब्दानुभेदेन दृश्यशब्दानुभेदेन सविकल्पः पुनर्द्विधा कामाद्याश्चित्तगादृश्याः कामाद्याश्चित्तगादृश्याः तत्साक्षित्वेन चेतनम् तत्साक्षित्वेन चेतनम् ध्यायेत् दृश्यानुविद्धोऽयम् समाधिः सविकल्पकः असङ्गः सच्चिदानन्दः स्वप्रभो द्वैतवर्जितः अस्मीति शब्दविद्धोऽयम्
समाधिः सविकल्पकः समाधिश्च विकल्पकः स्वानुभूतिरसावेशात् स्वानुभूतिरसावेशात् दृश्यशब्दावुपेक्ष्य तु दृश्यशब्दावुपेक्षतु निर्विकल्पः समाधिः स्यात् निर्विकल्पः समाधिः स्यात् निवातस्थितदीपवत् निवातस्थितदीपवत् हृदीव बाह्यदेशेऽपि हृदिर्बाह्यदेशेऽपि यस्मिन् कस्मिंश्च वस्तुनि यस्मिन् कस्मिंश्च वस्तुनि समाधिराद्यः सन्मात्रात् समाधिराद्यसन्मात्रात् नामरूपपृथक्कृतिः नामरूपप्रकृतिः अखण्डैकरसंवस्तु अखण्डैकरसंवस्तु सच्चिदानन्दलक्षणम् सच्चिदानन्दलक्षणम् इत्यविच्छिन्नचिन्तेयम् नित्यविच्छिन्नचिन्तेयम् समाधिर्मध्यमो भवेत् समाधिर्मध्यमो भवेत् स्तब्धीभावो रसास्वादात् भावो रसास्वादात् तृतीयः पूर्ववन्मतः तृतीयपूर्ववन्मतः एतैः समाधिभिः षड्भिर् नयेत् कालं निरन्तरम् कालं निरन्तरम् तदपि भगिनी किमपि तदपि अग्रे अपि पठितम् देहाभिमाने गलिते देहाभिमाने गलिते विज्ञाते परमात्मनि परमात्मनि यत्र यत्र मनो याति यत्र यत्र मनो याति तत्र तत्र समाधयः एवं ब्रह्मात्म स्वरूप विषये निरंतरम यदा चिंतनं क्रियते तदा आत्मस्वरूपावस्थानं कथं भवति। यदा आत्मस्वरूपावस्थानं भवति तदा तस्य किं फलम् इति एतत् फलमत्र एतस्मिन् श्लोके निर्दिष्टम्। देहाभिमाने गलिते इति अर्थात साक्षात् किम् अवगन्तव्यं भवति। आत्म साक्षात्कारः यदा भवति तदा तस्य आत्म साक्षात्कारस्य फलम् इत्युक्ते सा अवस्था, सा या अवस्था अस्ति सा अवस्था जीवन मुक्ति इति उच्यते। अर्थात तस्य देहस्य प्रारब्धं तु अस्ति, प्रारब्ध समाप्ति पर्यन्तं तेन देहेन स्थातव्यम्। यदा तस्य देह धारणस्य मूल कारणानि यानि कर्माणि आसन् तेषां कर्मणां फलं यदा एतेन देहेन भुक्तं तदा देहः पतितः भवति। यदा देहः पतितः भवति तदा मृतः इति उच्यते।
अतः साक्षात्कारानन्तरं प्रारब्धं यदि समाप्तं चेत् तस्मिन् समये एव देहं त्यक्त्वा गच्छति। यदि प्रारब्धः तस्य न समाप्तः, प्रारब्धः इतोपि अस्ति, प्रारब्धम् इतोपि अस्ति, तर्हि तर्हि प्रारब्धभोगाय तावत् कालं तेन एतस्मिन् जगति सदेहम् इत्युक्ते देहसहितं तेन स्थातव्यं भवति। परन्तु पूर्वं यथा तस्य जीवनमासीत्, प्रतिविषयं तस्य खेदः, क्रोधः, ईर्ष्या, द्वेषः, दुःखं, सुखम्, एवं तस्य जीवने उच्चावच्चावस्था अर्थात उच्च अवस्था कदाचित् कदाचित् अधावस्था, अवच्चावस्था इत्युक्ते अधावस्था इत्युक्ते कदाचित् उत्साहातिरेकः, कदाचित् दुःखातिरेकः, कदाचित् उत्साहः तथा च दुःखं द्वयमपि समानम्, एकम् अधिकम् एकं न्यूनं, समानम् अधिकं न्यूनम् इत्युक्ते निरन्तरं तस्य मनसि कश्चन भावः भवति स्म। सः भावः एव तस्य तादात्म्यम् अधिकृत्य आसीत्। इदानीं यदा तस्य स्वरूपबोधः जातः, स्वरूपबोधपरिणामेन तस्य एषा अवस्था इत्युक्ते यत्र निरन्तरं दुःखम् इत्यादिकम् अनुभूयते स्म, तदिदानीं नास्ति स्वभावतः। परन्तु एतत् कथं प्राप्तम्? निरन्तरम् अभ्यासेन। यदा निरन्तरम् अभ्यासं करोति, यतोहि यथा इदानीम् अहं स्त्री वा पुरुषो वा इति स्मरणाय अभ्यासः करणीयः भवति न भवति। यः कश्चनपि स्वात्मानं स्त्री वा पुरुषो वा इति निरन्तरम् अवगच्छति, स्मरत्येव। एवमेव नाहं स्त्री, नाहं पुरुषः, नाहं देहः एवं स्मर्यते न स्मर्यते। किमर्थम्? अभ्यासः विपरीतः अस्ति, भिन्नरूपेण अभ्यासः अस्ति। अतः एतस्य भिन्नाभ्यासस्य दूरीकरणाय पुनः एतस्य उपरि पृथक् संस्कारः आनेतव्यः भवति। अतः पृथक् संस्कारम् आनेतुं पुनः बहुवारम् अभ्यासः करणीयः भवति। बहुवारम् अभ्यासः करणीयः इत्युक्ते केवलं नाहं देहः इति करणं न पर्याप्तम्। नाहं देहः इति क्रियते, परन्तु पुरतः विद्यमानम् अन्यत् सर्वम् अस्ति, तत्र तु दृश्यते। वृक्षः चेत् न च सः वृक्षः इति करणीयं भविष्यति। न च स समुद्रः इति करणीयं भवेत्। न च स पर्वतः इति करणीयं भवेत्। पुरतः विद्यमानं पुनः काचित् पुरुषः आगच्छति, न च सः पुरुषः इत्यपि करणीयं भवेत्। अतः एतदर्थम् आत्मनः विषये इत्युक्ते ब्रह्म चैतन्यमदस्ति तस्य तद् यत् वास्तवं तद्विषये निरन्तरं चिन्तनम् आवश्यकमस्ति। निरन्तरं चिन्तनं करोति चेत् कः परिणामः भवति? निरन्तरचिन्तनेन परिणामः कः इत्युक्ते इदानीं विपरीत भावना एषाया अस्ति, विपरीत दृष्टिः एषाया अस्ति, सा दृष्टिः निर्गच्छति। यदा सा दृष्टिः निर्गच्छति तदा निरन्तरं ब्रह्मभावः तिष्ठति। इत्युक्ते यदा निरन्तरं ब्रह्मभावः तिष्ठति तदानीम् एव ब्रह्मस्वरूपवृत्तिः एषा या वृत्ति, ब्रह्माकार वृत्ति एषा या वृत्ति उच्यते, सा वृत्तिः अपि तस्मिन् स्वरूपे
लयं प्राप्नोति। लयं प्राप्नोति इत्युक्ते अभिभूता भवति। अभिभूता भवति तदानीम् एव अविद्या ग्रंथिः या अस्ति सा अविद्या ग्रंथिः गच्छति। अतः अत्र प्रयासः कीदृशः? गतपर्याये अस्माभिः दृष्टं यत्र यत्र मनः याति। पूर्वं किमासीत्? समाधि निमित्तं प्रयासः करणीयः भवति। पुरतः यत् किमपि आगतं तदा तस्य ऑपरेशन करणीयं भवति। यथा पुरतः जलं दृष्टं, पातुं जलम् आगतं, यदा जलं दृष्टं तदा जलमस्ति, जलं भाति, जलं प्रियम् इति ब्रह्मस्वरूपं। यतो हि अस्तित्वं, भातित्वं, प्रियत्वं सर्वदा भवति। एतेषां परिवर्तनं न कदापि। रूपस्य परिवर्तनं भवति, नाम्नः परिवर्तनं भवति। जलम् इत्यस्मिन् स्थाने सर्बत् भवितुमर्हति, कोल्ड ड्रिंक्स भवितुमर्हति, अन्य पेयं भवितुमर्हति, परन्तु तस्य अस्तित्वं, भातित्वं, प्रियत्वं तस्मिन् तु परिवर्तनं न भवति। अस्ति इत्यस्मिन् नास्ति इति न भवति, भाति इत्यत्र न भाति इत्यपि न भवति। अतः यत् मूलरूपम् अस्ति, यत्र यस्मिन् परिवर्तनं न कदापि विद्यते, तत् सर्वदा तिष्ठति। एवं निरन्तरं विचारः करणीयः भवति स्म। इदानीं किमस्ति? इदानीं पदार्थः दृष्टः, अनुक्षणमेव नामरूपं प्रति दृष्टिः न गच्छति, ब्रह्म एव तद्रूपेण प्रतिभाति इत्यर्थः। एवं भवति। अतः सर्वत्र दृष्टि कीदृशी अभवत्? ईशावास्या दृष्टिः अभवत्। एवं यदा दृष्टिः भवति, परं यथा श्लोके उक्तम्, एषा दृष्टिः कदा भवति? यदा परमात्मनः बोधः भवति तदा। विज्ञाते परमात्मनि, विज्ञाते परमात्मनि यदा एषा दृष्टिः भवति तदा। यदा आत्मनः विषये एवं चिन्त्यते चेत् अहमिति देहं त्यक्त्वा यदा चिन्त्यते, विचार्यते, मनः बुद्धिरित्यादिकं त्यक्त्वा यदा विचार्यते, तदा अभिमानः अस्ति वा? अभिमानः अस्ति चेत् मनसः धर्माः भविष्यन्ति, बुद्धेः धर्माः भविष्यन्ति, देहधर्माः भविष्यन्ति। अतः देहधर्मः भवति इत्युक्ते, इन्द्रियाणां धर्मः भवति इत्युक्ते, यदा कश्चन वदति अयि भोः वृद्धः भवान् अस्माभिः सह धावनक्रीडायां किमर्थम् आगच्छति? तदा वृद्धः इति श्रुत्वा क्रोधः भवेत् खलु। किमर्थं? श्रोत्रेन्द्रियं यदस्ति तत् कार्यं करोति, तत् श्रुत्वा मनसि तस्य प्रभावः भवति। अतः इन्द्रियतादात्म्यं, मनसः तादात्म्यं, देहस्य अवस्थां पश्यति। कश्चन वृद्धः वदति चेत् न रोचते, अतः देहं दृष्ट्वा देहतादात्म्यम्, एतत् सर्वं तादात्म्यं यदस्ति तत् किं सूचयति? देहं प्रति अभिमानः, अनात्मानं प्रति अभिमानः। अतः यदा कश्चन एवं वदति चेदपि मनसि तस्य न किंचनपि, न कश्चन, न कोऽपि प्रभावः भवति, किंचिदपि प्रभावः न भवति। तदानीं ज्ञातव्यं तद्विषयकः अभिमानः अस्माकं गतः इति। अतः देहाभिमाने गलिते, देहाभिमानः यदा गच्छति इत्युक्ते कंडीशन द्वयम्। एकं परमात्मनः बोधः, द्वितीयम् अनात्मनः अनवबोधः। परमात्मनः बोधः, अनात्मनः
अनवबोधः अर्थात अनात्मनः तादात्म्यं यदासीत् तस्य सर्वथा विस्मृतिः सर्वथा विस्मृतिः भवति चेत् यथा कश्चन पुरुषः स्वस्य नाम विस्मरति चेत् यावद्वारमपि तस्य नाम्नः कोऽपि रटनं करोति चेत् कः प्रभावः सः नाम विस्मृतवान् तथैव कश्चन अहं पुरुषः इति विस्मरति चेत् अहं स्त्री इति विस्मरति चेत् अहं देहः इति विस्मरति चेत् अतः एक्सिडेंटली विस्मरणं करणीयं नास्ति एक्सिडेंटली विस्मरणं करोति चेत् एक्सिडेंटली स्मरणमपि करिष्यति अत्र किमस्ति विचिन्त्य सम्यक् विचार्य तादात्म्यं यदस्ति तस्य परित्यागः करणीयः भवति यदा तत् क्रियते उभयमपि तादात्म्य परित्यागः आत्मज्ञानं विना न भविष्यति आत्मज्ञानं विना तादात्म्य परित्यागः अपि न भविष्यति अतः बहुषु भाषासु उक्तिः भवति यदा कश्चन उन्मत्तः अस्ति केचन विद्वांसः उक्तवन्तः एतस्य विवाहं कारयति चेत् एतस्य उन्मत्तता गच्छति इदानीं समस्या का अस्ति यावत् कालपर्यन्तम् उन्मत्तता न गच्छति विवाहः न भवति यावत् कालपर्यन्तं विवाहः न भवति उन्मत्तता न गच्छति कन्नड भाषायां प्रसिद्धमस्ति दृष्टान्तम् अन्य भाषासु अपि अस्ति यावत् विवाहः न भवति तस्य उन्मत्तता न गच्छति यावद् उन्मत्तता न गच्छति तस्य विवाहः न भवति अत्रापि तथैव अस्ति यावत् परमात्मनः बोधः न भवति तावत् देहाभिमानः न गच्छति यावत् देहाभिमानः न गच्छति परमात्मनः बोधः न भवति अतः अत्र अवगन्तव्यं भवति किमिति परमात्मनः बोधः इत्युक्ते परोक्ष ज्ञानम् श्रवणेन परोक्ष ज्ञानं भवति श्रवणेन परोक्ष ज्ञानं भवति इदानीं यदा वयम् उपनिषत् श्रवणं कुर्मः ब्रह्म तत्व वर्णनं शृणुमः अथवा तत्पदार्थ विवेचनं कुर्मः त्वं पदार्थ विवेचनं कुर्मः तत्त्वं पदार्थयोः ऐक्यं पश्यामः तदानीं किं भवति एतद् यदा चिन्तनं कुर्मः एवं प्रकारेण तदानीं तस्य परमात्मनः बोधः भवति अतः अयं बोधः यद्यपि जातः तथापि अभिमानः समाप्तः इति नास्ति सामान्य विषयाः केचन अभिमान धर्माः सन्ति ते गच्छन्ति यथा क्रोधः न्यूनः भवति अन्य जनान् प्रति द्वेष भावनाः न्यूनाः भवन्ति तादृश विषयाः न्यूनाः भवन्ति कलहः जीवने न्यूनः भवति यथा यथा एताः सर्वाः भावनाः न्यूनाः भवन्ति जायन्ते तथा तथा शान्तिः वर्धते सुखं वर्धते ललाटे प्रसन्नता वर्धते तत्सर्वं भवति इत्युक्ते सामान्य परिवर्तनं भवति परन्तु सर्वथा क्रोधत्यागः इति नास्ति सर्वथा द्वेषः गतः इति नास्ति मनसि कदाचित् भावना उत्पद्यते वयं गच्छन्तः भवामः कश्चन अस्मान् वदति काश्चन भगिन्यः भवन्ति आंटी इति श्रोतुं सिद्धाः न भवन्ति केचन पुरुषाः भवन्ति अंकल इति श्रोतुं सिद्धाः न भवन्ति अतः यदा कश्चन अंकल वदति स्म तदानीं ते कोपेन वदन्ति स्म कदाचित् मम अपेक्षया अधिकं वयः सः अपि मां किं वदति अंकल किञ्चित् अपसरति सः स्वात्मानम् अंकल न चिन्तयति ज्येष्ठः न चिन्तयति बालः एव चिन्तयति
अन्यान् अंकल इति वदति, अंटी इति वदति। एतत् श्रुत्वा मनसि काचित् विपरीता भावना विपरीत बुद्धि उत्पद्यते। परन्तु एतेन अभ्यासेन इत्युक्ते नाहं देहादि अभ्यासेन किं भवति, तस्मिन् समये कदाचित् कोऽपि वदति चेत् मनसि किञ्चित् प्रभावः भवति, परन्तु अनुक्षणं स्मरति देहार्थमुक्तमस्ति, नाहं देहः। अनन्तरं यः एकक्षणपूर्वं मनसि क्रुद्धः इति जायमानः भवति स्म, अपरस्मिन् क्षणे सः हास्यं करोति, हसति इति भेदः भवति। परन्तु अयम् अभ्यासः एकदा कोऽपि वदति चेत् तस्मिन् मनः अपि विचारं न करोति। एषा अवस्था प्राप्यते, एषा अवस्था अस्ति अभ्यासः। निरन्तराभ्यासेन एवं अवस्था प्राप्यते इति विपरीत भावनायाः कृते अभ्यासः अस्ति। परन्तु ब्रह्मतत्त्व ज्ञानार्थं तु एकवारं श्रुतं चेत् ब्रह्मतत्त्वं ज्ञातं, तस्य बोधः अभवत्। इदानीं ब्रह्मतत्त्व ज्ञानानन्तरं विपरीत अभ्यासस्य त्यागाय प्रयत्नः करणीयः भवति। तत्रैव ध्यानम् इति उच्यते, तदेव मुख्यं कार्यम् इति भवति, विपरीत बोधस्य त्यागाय। अतः शास्त्रेषु उच्यते श्रवणानन्तरं ज्ञानं भवति, श्रवणेन बोधः ज्ञानम्। अनन्तरं संशयाः सन्ति, संशय निराकरणाय चिन्तनं करणीयं भवति, अर्थात् तदुच्यते मननम्। विपर्ययः अस्ति, विपर्ययबोधः, विपरीत भावनाः सन्ति, तन्निराकरणाय तद्दूरीकरणाय निदिध्यासनम्। अतः श्रवणं मननं निदिध्यासनम् इति आत्मसाक्षात्कारस्य साधनानि सन्ति। एतेषाम् अभ्यासः आवश्यकः भवति। अतः एतेषां यदा अभ्यासं करोति, श्रवणानन्तरं ज्ञानम् अभूत्, ज्ञानं जातम्, इदानीम् अभ्यासं करोति, तेन अभ्यासेन देहाभिमानः गलितः भवति। अतः विज्ञाते परमात्मनि श्रवणेन एकवारं यदा बोधः अभवत्, इदानीं निरन्तरम् अभ्यासः करणीयः, तेन अभ्यासेन देहाभिमानः गमिष्यति। अतः यदा देहाभिमानः गतः, आत्मज्ञानम् इति बोधः इति यदा प्राप्तः, तदा यत्र यत्र मनो याति तत्र तत्र समाधयः, यत्र यत्र मनः गच्छति सर्वत्र परमात्मदृष्टि, परमात्मदृष्टि, परमात्मदृष्टि। पुनः बाह्यं भवतु वा अन्तः भवतु वा, यत्र कुत्रापि कल्पनाः वा मनसि वा अथवा इन्द्रियादिभ्यः बहिः दृष्ट्वा यत्र कुत्रापि यत्किमपि पश्यामः, मनसि या कापि वृत्ति उत्पद्यते, ये केऽपि विचाराः आगच्छन्ति, तत्र अस्माकं सा अवस्था एषा इदानीं प्राप्ता भवति। यदा एषा अवस्था प्राप्ता भवति, तदा एषा या वृत्तिः अस्ति, सा वृत्तिः पूर्वं किमासीत्, वृत्ति उत्पादनाय प्रयत्नः करणीयः भवति स्म। अनन्तरं वृत्ति इत्युक्ते ब्रह्माकार वृत्त्यर्थं पूर्वं प्रयत्नः आवश्यकः आसीत्। इदानीं विना प्रयत्नेन ब्रह्माकार वृत्ति उत्पद्यते। अन्ततो गत्वा इयं वृत्तिः, एषा ब्रह्माकार वृत्तिरपि निरन्तरं ब्रह्मस्वरूपेणेव तिष्ठति। अतः यदा ब्रह्मस्वरूपेणेव तिष्ठति, इदानीं वृत्तिम् उत्पादयितुम् अथवा वृत्तिं रक्षितुं प्रयासस्य आवश्यकता न भवति। यथा दीपं ज्वालयामः तर्हि दीपं ज्वालयितुं प्रयासः, ज्वलितः दीपः पुनः निर्वापितः न भवेत्, तदर्थं तस्य रक्षणस्य अभ्यासः।
रक्षितः दीपः इदानीं निरन्तरं तथा तिष्ठति निवातस्थितदीपवत् पुनः तस्य प्रयासस्य आवश्यकता नास्ति इत्युक्ते मनसि अन्ये विचाराः यदा आगच्छन्ति तेभ्यः विचारेभ्यः मनसः रक्षणम् इति तस्य प्रकाशितस्य दीपस्य रक्षणम् इति इत्युक्ते आत्मभावस्य ब्रह्माकारवृत्तेः रक्षणं तदरक्षणं कृतं चेत् अन्ततो गत्वा सा वृत्तिः अपि अभिभूता भवति केवलं ब्रह्माकाराकारिता एव तिष्ठति अतः तदा तदेव केवलं तिष्ठति इत्युक्ते समाधिः एवं समाधिः चेत् यस्य प्रभावेन वृत्तिः उत्पद्यते स्म यस्य प्रभावेन तादात्म्यं भवति स्म इदानीं तत् स्वयं शनैः क्षीणं भवति उदाहरणं यथा प्रतिदिनं वयं सम्यक् भोजनं कुर्मः क्षीरं पिबामः किञ्चित् कैलरी न्यूनं चेत् तादृशं किमपि स्वीकुर्मः हीमोग्लोबिन् वा किमपि न्यूनं चेत् तदर्थं किमपि स्वीकुर्मः एवं शरीरे सर्वं प्रतिदिनं स्थापयामः चेत् शरीरं स्वस्थं तिष्ठति खलु तिष्ठति एवमेव मनसः कृते प्रतिदिनं किमपि किमपि भोजनं दद्मः रूपम् इति भोजनं स्पर्शः इति भोजनम् एवं सर्व इन्द्रियाणां विषयाः शब्दस्पर्श शब्दश्रवणम् इति भोजनं मनसः एतत् सर्वं यदा दीयते बाह्यं सर्वं तदा मनः पुष्टं भवति इदानीम् एतत् सर्वं न प्राप्यते तदा मनः किं भविष्यति क्षीणं भविष्यति एवमेव देहस्य कृते यदि एतत् सर्वं किमपि न प्राप्यते चेत् देहः कति दिनानि तिष्ठति देहः अपि समाप्तः भवति देहः समाप्तः भवति मनसः भोजनं न प्राप्तं चेत् मनः समाप्त इत्युक्ते मनः समाप्तम् इत्युक्ते बाह्य भोजनं मनसः गतम् इदानीं मनसः केवलम् आन्तरिकं भोजनमस्ति इत्युक्ते मनः पूर्वं विषयेभ्यः सुखं प्राप्नोति स्म इदानीं स्वरूपात् सुखं प्राप्नोति अन्ततो गत्वा मनः अपि अमनीभावं प्राप्नोति इत्युक्ते मनः अपि मनवत् न तिष्ठति मनसः अमनीभावे इत्युक्ते तत्र न मनः न बुद्धिः इति एषा अवस्था भवति तदा केवलम् अहं ब्रह्म आत्मचैतन्यमात्रमेव यदा एषा स्थितिः आगच्छति तदा यथा मया उक्तं तदा मायायाः कार्यं तेषां का स्थितिः भवति इति अग्रिमश्लोकद्वारा उच्यते अग्रिमश्लोकं पश्यामः एतदेव अस्ति फलम् अर्थात् जीवन मुक्ति अवस्था एषा या अस्ति तस्याः अवस्थायाः एव निरूपणं तस्मिन् तस्य फलम् एव जीवन मुक्त्यावस्था पूर्णतः भवति अग्रिमश्लोकः भिद्यते हृदय ग्रन्थिः भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्व संशयाः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे तस्मिन् दृष्टे परावरे भिद्यते हृदय ग्रन्थे छिद्यन्ते छिद्यन्ते सर्वसंशयाः क्षीयन्ते क्षीयन्ते चास्य चास्य कर्माणि तस्मिन् तस्मिन् दृष्टे दृष्टे परावरे परावरे
मुण्डकोपनिषदि अयं मन्त्रः आगच्छति। सः एव मन्त्रः अत्र स्थापितः। विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते च अस्य कर्माणि तस्मिन् दृष्टे परावरे। अस्य इति पदं प्रथमं स्वीकरणीयम्। अस्य हृदयग्रन्थिः विद्यते, अस्य सर्वसंशयाः छिद्यन्ते, अस्य सर्वाणि कर्माणि क्षीयन्ते। कदा? तस्मिन् परावरे दृष्टे इति अन्वयः। अस्य इत्युक्ते भवतः भवत्याः मम। यः ध्यानं कुर्वन् अस्ति तस्य, यः ईशावास्य दृष्टिम् आनीतवान् अस्ति तस्य। अस्य इत्युक्ते ध्यातुः, यः मुमुक्षुः अस्ति तस्य, प्रयत्नरतः प्रयत्नशीलः तस्य। तस्य एवं प्रकारेण यथा षड्विध ध्यानमुक्तं तथा, अर्थात सर्वरीत्या सर्वविषयाणां सम्यक् चिन्तनेन सर्वत्र सर्वविषयेषु ब्रह्मात्मभावेन आनीत ब्रह्मात्मभावेन किं भवति? यदा एषा पूर्व अवस्था यदा उक्ता यत्र यत्र मनो याति तत्र तत्र समाधयः इत्युक्ते तत्र तत्र सर्वत्र मनसः समाधानं प्राप्तं। समाधि इत्युक्ते मनसः समाधानमेव। आधीयते अस्मिन् इति मनः इत्युक्ते अस्मिन् परमात्म तत्वे मनसः सम्पूर्णतः आधानम् अभवत् इत्युक्ते मनसि विकल्पाः सर्वे समाप्ताः, न अन्या काचित् वृत्तिः, एकमात्रं परमात्म वृत्तिः एव, परमात्म भावः एव। एवं चेत् किं भवति? अस्य हृदय ग्रंथिः विद्यते। हृदय ग्रंथिः इत्युक्ते पारिभाषिकः शब्दः अस्ति हृदय ग्रंथिः। यतोहि हृदये इत्युक्ते अंतःकरणे एव तादृश संबंध बंधनम् अस्ति। संबंधस्य अर्थः एव अस्ति समान रूपेण समान भावेन कुत्रचित् यत्र अस्माकं समानता दृश्यते तत्र बन्धनमस्ति। अतः सम्यक् बध्यते इति संबंधः, सम्यक् बध्नाति वा इति संबंधः। अतः अत्र हृदय ग्रंथिः, हृदयस्य बन्धनमस्ति। हृदयस्य बन्धनं हृदय ग्रंथि इत्युक्ते अत्र अंतःकरणं तथा च चिदाभासः द्वयोः बन्धनं जातमस्ति। द्वयोः स्थितिः तु सामान्या अस्ति। यथा पूर्वम् अस्माभिः विचारितमासीत् चैतन्यं सर्वत्र अस्ति, सर्वदा अस्ति। तत्र एकं फैक्टर आगतं माया द्वारा, किम्? अंतःकरणम् इत्युक्ते सूक्ष्मदेहः। इदानीम् अंतःकरणं चैतन्यम् एतदभवत्। चैतन्यं सदा सर्वदा सर्वत्र अस्ति, अंतःकरणम् एकं प्राप्तम्, अतः अंतःकरणं शुद्ध पदार्थः, तस्मात् तत्र चैतन्यस्य प्रतिबिम्बनम् आभासः अभवत्, चिदाभासः। इदानीं चिदाभासः आभासः इत्युक्ते चैतन्यस्य तत् प्रतिबिम्बनम् अंतःकरणम् एतत् निरन्तरं भविष्यति।
शुद्ध पदार्थे प्रतिबिंबनम निरंतरं भविष्यति इत्युक्ते यथा दर्पणः अस्ति दर्पणस्य पुरतः यावत् कालपर्यन्तं पदार्थः अस्ति तस्मिन् दर्पणे तस्य प्रतिबिंबनं भविष्यति खलु। इदानीं पदार्थः कदाचित् समाप्तः भवितुमर्हति, चैतन्यं तु सदा सर्वदा अस्ति, अतः तस्य प्रतिबिंबनं कदापि नास्ति इति वक्तुं न शक्यते। इदानीं तस्मात् तत् बन्धनं प्राप्य अतः चैतन्यस्य गुणधर्माः यतो हि तस्मिन् मूलभूतस्य बिम्बस्य ये धर्माः ते धर्माः प्रतिबिम्बे अपि प्रतीयन्ते, अतः तान् धर्मान् अधिकृत्य अत्र अभिमानः उद्भूतः। उद्भूतः अयम् अभिमानः एव तस्य हृदयस्य ग्रन्थिः अस्ति। अथवा सामान्यपदेन अवगन्तुं प्रयासं कुर्मश्चेत् अविद्या एव तत्र मूलं कारणमस्ति। अविद्यायाः कारणात् कामः उत्पद्यते, कामं पूरयितुं कर्माणि भवन्ति। अतः एतत् त्रयम्, एकं लेयर् अविद्या, तस्मात् उत्पन्नः कामः, कामानि पूरयितुं कर्माणि, एतदेव सम्यक् बद्धम्। अतः अत्र हृदयस्य ग्रन्थिः इत्युक्ते अविद्या काम कर्म इति। इदानीं यदा परमात्मबोधः भवति, आत्मचैतन्यस्य बोधः भवति, तदा वस्तुतः एकस्मिन् क्षणे एव सर्वं समाप्तं भवति, परन्तु तत् क्षणमानेतुं बहु प्रयासः क्रियते। कर्म द्वारा एतत् शिथिलं क्रियते। इत्युक्ते आबहोः कालात् यः अभ्यासः कृतः तस्मात् अविद्या काम कर्मणाम् एषा या ग्रन्थिः अस्ति, हृदय ग्रन्थिः, सा मन्दं मन्दं शिथिला भवति, अनन्तरम् उद्घाटिता भवति। इत्युक्ते प्रयासेन, चिन्तनेन अथवा सामान्यं चिन्तयामश्चेत् श्रवणेन, मननेन, निदिध्यासनेन पुनः अंतःकरण शुद्ध्यर्थम, यतो हि अंतःकरण शुद्धि नास्ति चेत् श्रवणेन उत्पन्नं ज्ञानमपि मननेन अपि न साध्यते। तत् ज्ञानं पूर्णतः इत्युक्ते यत् परोक्षं ज्ञानमस्ति तत् अपरोक्षं तदा भवितुमर्हति यदा अन्तः शुद्धिः अस्ति। अतः तादृश प्रयत्नैः अंतःकरणे इदानीं शुद्धता, अतः ज्ञानोत्पत्ति निमित्तं सज्जता, अतः ज्ञानोत्पत्तिः, पुनः तदर्थं प्रयासेन एतत् सर्वं पूर्वं यत् कृतं तेन बन्धनं शिथिलं तु आसीदेव। अतः शिथिलमपि बन्धनमासीत्। पुनः निरंतरं यदा एवं स्थिति प्राप्ता तदा अविद्या काम कर्म ग्रंथि छेदनम् अभवत्। इत्युक्ते अविद्या काम कर्म ग्रंथिः इदानीम् उद्घाटिता, छिन्ना, गता तेन प्रयासेन। यदा अविद्या एव मूलतः गता तदा कामनाः न उत्पद्यन्ते, यदा कामः न उत्पद्यते तदा कर्म अपि नास्ति। अविद्या नास्ति चेत् पुनः आकांक्षाः न भवन्ति। आकांक्षाः न भवन्ति इत्युक्ते तासाम् आकांक्षाणां विषये, तेषां कामानां विषये प्राप्यते उत न प्राप्यते
एतत् कर्म कुर्मः चेत् एषः मार्गः सम्यक् अस्ति उत नास्ति, आजीवनम् एवं यज्ञादि कर्म कृत्वा अग्निहोत्रादि कर्म कृत्वा स्वर्गः प्राप्यते उत न प्राप्यते किं जानीमः इति संशयः अस्ति। अतः संशयानामपि निवृत्तिः भवति। यतोहि अविद्यानिवृत्तिः तदा अविद्यायाः परिवारः अपि निवृत्तः भवति। अविद्या अविद्यायाः परिवारः अस्ति काम कर्म इति। अतः सपरिवारम् अविद्या निवृत्ता भवति। यदा सपरिवारम् अविद्या निवृत्ता भवति इत्युक्ते इदानीं कस्मिन्नपि विषये संशयाः अपि न सन्ति। अतः सर्वसंशयाः अपि छिद्यन्ते, छिन्नाः, नष्टाः। सर्वसंशयाः छिन्नाः, अविद्याग्रन्थि भेदनं जातम् इत्युक्ते अविद्यानिवृत्तिः अभवत्। यदा अविद्यानिवृत्तिः अभवत् तदा यानि कर्माणि अधिकृत्य मया कृतम् इति आसीत् इदानीं तत्र ममता नास्ति, अहंकारः नास्ति। बहवः किं कुर्वन्ति, बहुधनम् अर्जयन्ति, अनन्तरम् अन्ततो गत्वा देहत्यागं कुर्वन्ति। यदा देहत्यागं कुर्वन्ति देहं त्यक्त्वा गच्छन्ति, परन्तु मनः तस्मिन् धने आसीत्, अनिवार्यतया देहस्य त्यागः करणीयः प्रारब्धं समाप्तम् इति कारणात्। अतः मनः तत्र अस्ति, तस्मात् कदाचित् मरणानन्तरमपि मुक्तिः न प्राप्यते। तत्र एव ते अटनं कुर्वन्ति। अथवा यथा पूर्वं सा एका सनत्कुमार नारदयोः संवादः उक्तः आसीत्, कदाचित् कठोपनिषत् कक्षायाम् आसीत्। एकस्मिन् ग्रामे एवमेव वार्तालापं कुर्वन्तः एते गच्छन्ति स्म। तदा एकं दृश्यं दृष्ट्वा सनत्कुमारः किञ्चित् हसितवान्। तस्य हास्यं दृष्ट्वा प्रसङ्गः न आसीत् वार्तालापे हास्यस्य, अतः स्वाभाविकतया प्रश्नः भवति, नारदस्य मनसि प्रश्नः अभवत् किमर्थं हास्यमिति। तदा सनत्कुमारः वदति, तं ताम् अजां पश्यति खलु, कदाचित् कुत्रचित् अजा इति उच्यते, कदाचित् गर्दभः अपि उच्यते। अजा इति पूर्वं श्रुतम् आसीत्, इदानीं गर्दभं स्वीकृत्य पश्यामः। कश्चन गर्दभः तत्र आसीत् एकस्मिन् आपणे। तत्र गत्वा गर्दभाः अश्वाः एते चणकं बहु अधिकं खादन्ति, रोचते। अतः तत्र चणकगोणी आसीत्, गत्वा मुखं स्थापितवान्। यदा मुखं स्थापितवान् चणकं खादितुम्, अन्य आपणेषु सः चणकं न खादति स्म, केवलं तत्रैव आगत्य खादति स्म। तदा एकः बालकः आसीत्, दण्डं स्वीकृत्य ताडितवान्। यदा दण्डं स्वीकृत्य ताडितवान् तदानीमेव सनत्कुमारः हसितवान्। कारणं किं, सम्बन्धं दर्शयति। पूर्वजन्मनि अयं गर्दभः एतस्य आपणस्य स्वामी आसीत्, अयं पुत्रः एतस्य पूर्वजन्मनि यः श्रेष्ठी आसीत् तस्यैव पुत्रः अयम्। इदानीं स्वकर्म प्रभावेन अयं गर्दभः जातः, सः एव श्रेष्ठी गर्दभः अभवत्। पुत्रः इदानीं न जानाति मम पिता एषः। गर्दभः पूर्वसंस्कारेण इत्युक्ते मम एव आपणः इति तस्य जीवस्य पूर्वसंस्कारः इति कारणात् गर्दभः तत्र गत्वा किञ्चित् मम एव अस्ति, बुभुक्षा अस्ति, किञ्चित् खादामि इति कृत्वा खादति। परन्तु पुत्रः तु न जानाति अयं मम पिता इति, सः दण्डं स्वीकृत्य ताडयति। अर्थात् मूलं कारणं किमस्ति, अज्ञानम्। यदि बालः जानीयात् तर्हि न ताडयेत्। आहत्य जगति प्रवृत्तेः, अर्थात् अविद्या अस्ति इति कारणात् प्रवृत्तिः, कामोत्पत्तिः, कामनानाम् उत्पत्तिः। एवं एतेषां सर्वेषां मूलं किमस्ति, अविद्या अर्थात् अज्ञानम्।
अज्ञान निवृत्ति कथं भवति? ज्ञानेन, ज्ञानद्वारा अज्ञान निवृत्ति। एवं यदा अज्ञान निवृत्तिः अभवत्, कामनाः न सन्ति, संशयाः अपि न भवन्ति अन्य विषयेषु, आत्म अनात्म विषये अपि संशयाः तदानीं न भवन्ति। यावत् काल पर्यन्तं संशयः भविष्यति तावत् काल पर्यन्तं हृदय ग्रंथि छेदनम् अपि न संभवति। अतः संशय निवृत्ति अनन्तरमेव अनुक्षणम् अविद्या निवृत्तिः गच्छति एव। परन्तु मूलं कारणं किमस्ति? आत्मज्ञानमेव। अतः आत्मज्ञानेन निरन्तरम् एवं समाधि अवस्था द्वारा निरन्तरं चिन्तनेन ब्रह्माकार वृत्ति यदा लयं प्राप्नोति, अभिभूता भवति, केवलं ब्रह्म स्वरूपावस्थानमेव तिष्ठति, तस्मिन् समये तस्य अज्ञान नाशः भवति, अविद्या नाशः भवति, अविद्या ग्रंथि छेदनं भवति। यदा अविद्या ग्रंथि, अविद्या काम कर्म इति ग्रंथि इति छेदनं भवति। अविद्या काम कर्म ग्रंथि छेदनम् इत्युक्ते जड़ चेतनयोः संबंध विच्छेदः। संबंध विच्छेदः इत्युक्ते यावत् काल पर्यन्तं देहः अस्ति, प्रारब्ध भोगः अस्ति, प्रारब्ध भोगः अस्ति इत्युक्ते अविद्या काम कर्म ग्रंथि छेदनानन्तरम् अपि जड़ चेतनयोः संबंधः अस्ति। परन्तु अयं संबंधः पूर्वम् अज्ञात संबंधः आसीत्, इदानीं ज्ञातम् अस्ति। अज्ञात संबंधः इत्युक्ते तदानीं संबंधः अस्ति इति आसीत्, इदानीं संबंधः न संभवति, नास्ति इति अस्ति। आत्मा ब्रह्म चैतन्यं स्वरूपतः असंगः। यदि आत्मनः संगः न भवति तर्हि आत्मनः आभासस्य संगः अपि कथं भवितुमर्हति? पुरतः दर्पणं स्वीकृत्य मुखं पश्यामः, इदानीं दर्पणस्य मम च भवतः च मुखस्य संबंधः अस्ति वा? यावत् काल पर्यन्तं दर्पणः अस्ति, मुखं दृश्यते तावदेव। यदि संबंधः भवति तर्हि दर्पणात् मुखम् अपसारयामः, तदानीमपि मुखं तत्र भवेत्, नास्ति एव। अतः वस्तुतः व्यावहारिक दृष्ट्यापि दर्पण इत्युक्ते दर्पणे विद्यमानं प्रतिबिंबं यदस्ति पुनः बिंबं च, द्वयोः मध्ये अपि संगः नास्ति एव। यतोहि अत्र तु व्यावहारिकं दृष्टान्तम् अस्माभिः दृश्यते, अवलोक्यते। मूलं पश्यामः चेत् ब्रह्मणः चैतन्यस्य आत्मनः कदापि संगः न संभवति, असंगः। अतः असंगोऽहम् असंगोऽहम् इति वयं वारं वारं स्मरामः। अयम् असंगः आत्मा, इदम् असंग आत्मचैतन्यम्। एतस्य कदापि संगः एव न संभवति, संगः एव न संभवति इति बोधः अस्ति, ज्ञानम् अस्ति चेत् इदानीं दृश्यमानः संगः कथमस्ति? मिथ्या। यथा रज्जुसर्पः अथवा मृगजलं दृश्यते परन्तु नास्ति। यदि स्मरन्ति चेत् पूर्वमपि मया उक्तमासीत्, समस्या मायायाः शक्तिद्वयमस्ति खलु। स्मर्यते? एतस्मिन्नेव ग्रन्थे आगतमस्ति, मायायाः शक्तिद्वयमस्ति। एका
आवरण रूपा, अपरा विक्षेप रूपा। हाँ? शक्तिद्वयं हि मायाया विक्षेपावृत्ति रूपिणी इति किमपि आसीत्, स्मर्यते? विक्षेप आवृत्ति रूपकम, विक्षेपावृत्ति रूपकम, अर्थात विक्षेप रूपकम आवरण रूपकम च इति। आवरण शक्ति ही विक्षेप शक्ति ही। विक्षेप शक्ति किम करोति? ब्रह्मांडांतम जगत सृजेत, अर्थात संपूर्ण जगतः सर्जनम सृष्टिम विक्षेप शक्ति करोति। आवरण शक्ति किम करोति? आवृणोति तत्परमात्मानं ब्रह्म चैतन्यम आवृणोति। इदानीं समस्या विक्षेप शक्तौ अस्ति वा आवरण शक्ति शक्तौ अस्ति? विक्षेप शक्तौ समस्या नास्ति एव, समस्या आवरण शक्तौ अस्ति। विक्षेप शक्ति तु अस्माकं कृते हेल्पफुल भवति, सहायिका अस्ति। चिन्तयतु, केवलम् आवरण शक्ति स्यात्, ब्रह्म परमात्मानं आच्छाद्य तिष्ठति, तदा मुक्ति कदापि न संभवति, ज्ञातुमेव न शक्नोति। विक्षेप शक्ति द्वारा इत्युक्ते, विक्षेप शक्ति इत्युक्ते वैयक्तिकं पश्यामः चेत् स्थूलदेहः, सूक्ष्मदेहः अर्थात् मनः, बुद्धिः, चित्तम्, अहङ्कारः, एतत् सर्वं विक्षेप शक्ति द्वारा अस्ति। विक्षेप शक्त्या एतदेव जगत्। इदानीं मनः नास्ति चेत् ब्रह्मणः ज्ञानमपि नास्ति, चिन्तनार्थं मनः अपि नास्ति, ब्रह्मणः बोधः नास्ति, आवरण शक्ति द्वारा चिन्तनार्थं द्रष्टुं पदार्थः अपि नास्ति। अतः अस्ति भाति प्रियं रूपं कथं करिष्यति? नाम किं रूपं किं? विक्षेप शक्तिरेव नाम रूपं किल। इदानीं विक्षेप शक्तिरेव नास्ति, नाम रूपं नास्ति, तर्हि कुतः किं निष्कासयिष्यति? अतः न संभवति। एतदर्थं विक्षेप शक्तिः अस्माकं कृते सहायिका अस्ति, हेल्पफुल अस्ति, हेल्प कर्तुम् अस्ति। एतद्द्वारा वयम् आत्मस्वरूपबोधं प्राप्तुं शक्नुमः, प्राप्नुमश्च। अतः समस्या विक्षेप शक्तौ नास्ति, आवरण शक्तौ अस्ति। तर्हि प्रयासः कुत्र करणीयः भवेत्? इदानीं किमर्थं सर्पः दृश्यते? प्रश्नेन सर्पः न गच्छति, अपि तु रज्जुः अस्ति, तस्य ज्ञानम् आवश्यकम्। मृगमरीचिका अस्ति मरुस्थले, तदा मरुस्थले जलम् इति यद् दृश्यते, तत्र बोधः चेत् मरुस्थलमस्ति, अत्र जलं दृश्यते इति, एकवारम् अत्र मरुस्थलमस्ति, जलं न सम्भवति इति ज्ञातं चेदपि द्वितीये दिने जलं तत्र न दृश्यते वा? दृश्यते भवति, परन्तु सत्यत्व बुद्धि नास्ति, वास्तविकं जलं नास्ति, केवलं दृश्यते। एवमेव अत्र चित् अर्थात चैतन्यम, चित् प्रतिबिंबं च इत्युक्ते आभासः द्वयोः मध्येपि भविष्यति। यावत् कालपर्यन्तम् अंतःकरणमस्ति, बोधानन्तरमपि हृदयग्रन्थिछेदनानन्तरमपि अंतःकरणं तु अस्ति। अतः तत्र चैतन्यस्य प्रतिबिम्बनम् अभ्यासः, तत्र च प्रतिबिम्बनम् इत्युक्ते चैतन्यस्य अवभासः अपि भविष्यति। परन्तु इदानीं बोधः अस्ति, कथं? मृगजलमिव। तत्र सत्यत्व बुद्धि न भविष्यति। अतः सत्यत्व बुद्धि न भवति चेत् किं भवति? पुनः एतानि कर्माणि मया कृतानि इति नास्ति, एतानि कर्माणि तु जातानि देहात् देहेन्द्रियादिभिः जातानि सन्ति, मम तु संगः एव नास्ति, अहं तु असंगः। एवं तात्पर्यं किमस्ति? तस्य धनिकस्य समक्षं विद्यमानं सम्पूर्णमपि धनं
यत् मूलतः जगति गमनागमनस्य कारणं भवति स्म तद्धनम् इदानीं तस्य कृते कारणं न भवति। अस्ति भवतु, त्यजति, किमपि नास्ति, अतः तद्बन्धनकारकं नास्ति। एवमेव विचारं करोति चेत् अस्माभिः कृतानि सर्वाणि पूर्वकर्माणि यानि सञ्चितरूपेण सन्ति तानि तेषु यदि मम इदानीं तादात्म्यं नास्ति तानि यावन्त्यपि कर्माणि स्युः महालयः अस्ति चेत् किं, सम्पूर्णं साम्राज्यम् अस्ति चेत् किम्। अतः जनकः वदति, यदा जनकपुर्यां नगर्याम् अग्निप्रदीप्तः भवति तदा सः किं वदति, मम किमपि न दह्यति न ज्वलति, मम किमपि नास्ति, प्रदीप्तायां मिथिलायां न मे किंचन दह्यति इति वदति। इत्युक्ते एवं अस्माकं वैयक्तिकमपि अस्ति। एवं चेत् अनन्तरं यदि तानि कर्माणि न सन्ति, कामः नास्ति, पूर्वकृत संचितानि कर्माणि अपि इदानीं निरुपयुक्तानि भवन्ति, तदर्थं देहः एव न प्राप्यते। यदा देहः न प्राप्यते, भोगः अस्ति चेत् तदर्थं देहः आवश्यकः, देहः एव न प्राप्यते इत्युक्ते सूक्ष्मदेहः एव तदानीं तादात्म्यं यदा त्यक्तं भवति सूक्ष्मदेहः एव समाप्तः भवति। यदि सूक्ष्मदेहः समाप्तः चेत् सूक्ष्मदेहः एव भोगार्थं भोगायतनम् अस्ति, अनन्तरं स्थूलदेहः तस्य सूक्ष्मदेहः भोगसाधनम् अस्ति, सो स्थूलदेहः तस्य भोगायतनम् अस्ति इति तत्त्वविवेके पठितम्। अतः भोगायतनस्यपि आवश्यकता न भवति। मनुष्यः अस्ति चेत् गृहनिर्माणं करोति, मनुष्यः एव नास्ति चेत् गृहनिर्माणं कः करोति। अतः आयतनमपि नावश्यकं, गृहमपि नावश्यकं। तस्मात् तस्य एषः यः अयं जीवनमुक्तः सः देहत्यागानन्तरं विदेहमुक्तः भवति, पुनः देहप्राप्तिरपि न भवति। एषा स्थितिः कदा प्राप्यते, यदा तस्य सर्वे संशयाः निर्गताः भवन्ति। कथं निर्गताः भवन्ति? समाधि कारणात्, आत्मसाक्षात्कारेण। हृदयग्रन्थि तस्य छिन्ना भवति। कथं छिन्ना भवति? आत्मसाक्षात्कारेण, आत्मनः अवबोधेन, आत्मनि अवस्थानेन स्थिति भवति। तस्मात् एवं चेत् तस्य कर्माणि अपि सर्वाणि नष्टानि, अतः क्षीयन्ते च अस्य कर्माणि। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते हे अर्जुन इति उक्तं खलु। अतः तस्य कर्माणि अपि नष्टानि। कदा? तस्मिन् परावरे दृष्टे। परावरे इत्युक्ते तद्यत् आत्मचैतन्यं ब्रह्म परमात्मानमस्ति, तत् परमात्मानं यदा दृष्टम् इत्युक्ते यदा तस्य स्वस्य स्वयं आत्मसाक्षात्कारः भवति तदा। एवं चेत् सः इदानीं न पुनः संसारं प्राप्नोति, न पुनः तस्य जन्म मरणादि क्रिया भवति इति। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामी। ओम ओम धन्यवादः स्वामी। ओम धन्यवादः स्वामी। ओम ओम धन्यवादः स्वामीजी। ओम स्वामिनः कृते एक संशयः इति मम अवगमनम्। एवं
तद् इदानीं भवद्भिः उक्तं मायायाः विक्षेपशक्तिः आवरणशक्तिः द्वयम् इति विक्षेपशक्तिः सहायकी इति तर्हि मनुष्यजीवानाम् एव एवं मायाशक्तिः द्वयमपि दर्शयति वा अन्य सर्वं मनुष्यजन्म विहाय अन्य सर्वमपि केवलं भोगार्थम् इति भवद्भिः उक्तं केवलं भोगार्थम् एव मोक्षं प्राप्तुं तत्र किमपि कर्तुं न शक्यते इति तर्हि एवं तर्हि मायायाः विक्षेपशक्तिः तादृश जीवानां मध्ये नास्ति वा केवलम् आवरणशक्तिः एव प्रयुक्तं भवति वा इति सर्वे अवगतवन्तः वा प्रश्नं न अवगतवन्तः ते माया केवलं मनुष्याणां कृते एव भवति इति वा प्रश्नः एवं अहम् अवगतं मया द्वयम् इति स्वामिनः उक्तवन्तः एकं पठितम् अस्माभिः अपि ग्रन्थे एकं तु विक्षेपशक्तिः अन्यं तु आवरणशक्तिः इति विक्षेपशक्तिः तु अस्माकं सहायकी एव मनुष्याणां कृते साहाय्यमेव करोति तदर्थमेव वयं चिन्तयामः तदर्थमेव मुक्तिं प्राप्तुं प्रयत्नमपि कुर्मः इति अन्य जीवाः सर्वे अपि केवलं भोगार्थमेव सृष्टिं प्राप्तवन्तः इति किल केवलं मनुष्यजन्मम् एव एवं कर्तुं शक्यते मनः इति सिक्स्त् सेन्स् अस्ति तत्र इति सैन्स् मध्ये अपि पठितवन्तः एवं तर्हि विक्षेपशक्तिः मायायाः विक्षेपशक्तिः केवलं मनुष्याणाम् उपरि एव भवति वा अन्य जीवेभ्यः नास्ति वा केवलम् आवरणशक्तिः एव अस्ति वा तेषां भवती आवरणशक्ति विक्षेपशक्ति विषये न अवगतवती एव एकवारं पुनः सर्वं शृणोतु अत्र आवरणशक्तिः विक्षेपशक्तिः मनुष्याणां कृते पशूनां कृते नास्ति इति विषयः एव नास्ति मनुष्यः अपि इत्युक्ते मनुष्यस्य देहः जगतेव अस्ति भूतभौतिकमेव अस्ति सर्वं भौतिकमेव अस्ति पशुपक्षिणामपि देहः अपि भौतिकमेव अस्ति अतः एतत् सम्पूर्णं यदस्ति तदेव विक्षेपशक्त्या इत्युक्ते यत् ब्रह्मात्मचैतन्यं यस्य देहः नास्ति तदेव ब्रह्मात्मचैतन्यम् इदानीं भिन्नभिन्नदेहरूपेण दृश्यते यद् ब्रह्मात्मचैतन्यं यस्मिन् कर्म नास्ति कामनाः न सन्ति तदेव ब्रह्मात्मचैतन्यम् इदानीम् अन्यूनं मोक्षस्यपि कामनां तु करोति यः ब्रह्म चैतन्यम् आत्मा बद्धः नास्ति सः इदानीं बद्धः इति चिन्तयित्वा मुक्तेः प्रयासं करोति अतः प्रश्नः सः नास्ति तत्र विक्षेपशक्तिः नास्ति अत्र विक्षेपशक्तिः नास्ति मूलं पठतु तत्त्वबोधम् एकवारं पश्यतु एतदपि पश्यतु इत्युक्ते विक्षेपशक्तिः इति किं कार्यं किम् आवरणशक्तिः इति किं कार्यं किम् एकवारं पठतु किञ्चित् तद्विषये तदा स्पष्टता भविष्यति इदानीं देहादिप्राप्तिः यदस्ति देहादिषु मनुष्याणां कृते चिन्तनं सौकर्यमस्ति परन्तु पशवः चिन्तनं न कुर्वन्ति इति नास्ति पशवः अपि चिन्तनं कुर्वन्ति कदाचित् दण्डं स्वीकृत्य गच्छति चेत् पशुः पलायनं करोति किल चिन्तनं विना कथं पलायनं करोति एषः इदानीं मां मारयितुम् आगच्छति एते मनुष्याः बहुदुष्टाः सुखेन उपवेष्टुमपि न स्थापयन्ति चिन्तयति खलु तस्मादेव पलायनं करोति मनुष्यं दृष्ट्वा पुरतः यदा कश्चन आगच्छन् भवति कश्चन पशु किमर्थं गर्जनां करोति किमर्थं पशवः मुण्डं शिरः चालयन्ति
मुण्डीं चालयन्ति ताडनं कर्तुं न आगच्छतु दुष्टः अयं किमर्थं भवति तेष्वेव पालितपशवः तान् द्रष्टुं धावनं कृत्वा आलोडनं कुर्वन्ति शरीरे भवन्ति खलु अतः तेपि चिन्तनं को बुद्धिः अस्ति नास्ति इति न मनः अस्ति परन्तु स्वाभाविकतया तेषां वृत्तिः नास्ति अत्र कथनस्य सर्वथा तात्पर्यम् एवं नास्ति यत् पशुः मोक्षं प्राप्तुं न शक्नोति पुराणेषु बहवः पशवः पक्षिणः यथा जटायुः संवादं करोति स्म किल सम्पातिः सम्पातिः अपि रक्षणाय प्रयासं कृतवान् किल सीतायाः रक्षणाय प्रयासं कृतवान् आम्। सः अपि राम राम इति रटनं करोति स्म हम्म। शुकः एकः शुकः आचार्य शिव पार्वती संवादं श्रुतवान् खलु आम् श्रुत्वा तस्य बोधः अभवत् आम् आम् काकभुषुण्डिः वाल्मीकि रामायणे आगच्छति खलु काकभुषुण्डिः काकभुषुण्डिः कति न जाने कति ब्रह्मा सृष्टिं कृतवन्तः तेषां सः दर्शनं कृतवान् वर्णनं करोति खलु अयं ब्रह्मः अमुक समये सृष्टिं कृतवान् तदानीं माम् एतत् दृष्टवान् अनन्तरं तस्य शतवर्षाणि समाप्तानि ब्रह्मा गतः अपरा ब्रह्मा सृष्टिं कृतवान् अहं दृष्टवान् इति वदति खलु काकभुषुण्डिः परमात्मनः वर्णनं करोति आत्मज्ञानी अस्ति खलु जानाति ब्रह्मज्ञानमस्ति अतः सर्वथा यदा उच्यते चेत् सर्वथा एवमस्ति इति नास्ति महाभारते जडभरत इति नाम्ना एकं पात्रमस्ति पूर्वजन्मनि सः महाराजा भरतः आसीत् खलु अनन्तरजन्मनि सः मृगः अभवत् यदा मृगः अभवत् तदानीमपि सः स्वरूपं स्मरति स्म न स्मरति चेत् पशुरेव स्मरति चेत् नाहं पशु नाहं मृगः इति जीवति स्म पुनः अनन्तरं मनुष्यरूपेण जन्म प्राप्य भरतः इति अभवत् सः पुनः जडभरतः इति अभवत् यदा जडवत् आचरणं कृतवान् यतोहि स तस्य आत्मविस्मृतिः नासीत् अतः सर्वथा एते नियमाः एवं सन्ति इति नास्ति अपवादरूपेण द्रष्टव्यम् एकं तत्तु केवलं कर्मभोगविषये उक्तम् पशवः स्वाभाविकतया पक्षिणः पशवः इति तिर्यक् योनिः उच्यते परन्तु योनिषु चतुरशीति योनिषु एव चतुरशीति लक्ष योनिषु एव सन्ति तत्र एका योनिः अस्ति मनुष्यस्य अतः सर्वेपि समानाः एव सन्ति परन्तु मनुष्य योनि यदा अस्ति तदा मनुष्य योनि कर्मणां विशेष अवस्था यदा प्राप्यते तदा सः मनुष्यः भवति अयम् एषा या अवस्था अस्ति इयम् अवस्था तादृशकर्माणि कर्तुम् अवसरं ददाति वैदिककर्माणि कर्तुम् अवसरं ददाति अन्या या योनि अस्ति तत्र वैदिककर्माणि कर्तुम् अवसरः नास्ति न प्राप्यते इति भेदम् अधिकृत्य यदि एवं न स्यात् तर्हि वनेषु सर्वत्र विद्यालयाः स्युः तेषां शुकविद्यालयः शुकाः पठन्तः स्युः अथवा सर्वेषां सामान्यं समरसता विद्यालयः सर्वे पशवः तत्र गजाः सिंहाः ते सर्वेपि वेदाध्ययनं गच्छन्तः स्युः सृष्टेः क्रमः परन्तु सम्पूर्णापि सृष्टिः विक्षेपशक्त्या एव अस्ति इति अवगन्तव्यम् अतः अत्र द्वयोः मध्ये भेदः अस्माभिः सम्यक् ज्ञातव्यः भवति ओम शान्तिः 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 अस्तु इतोपि अग्रे अधिकम् अवगन्तव्यम् इति निश्चयेन अवगन्तव्यं यतः यदा मनसि प्रश्नः उद्भवति तदा पुस्तकम् उद्घाटयतु तत्सर्वं चिन्तयतु पठतु अन्ततो गत्वा न अवगतं चेत् पृच्छतु धन्यवादः
अस्तु